जय हनुमान, जय श्री राम, जय जय सीताराम। भक्तों, क्या आप जानते हैं कि 11 मुखी हनुमान जी का यह चमत्कारी मंत्र हजारों लोगों को करोड़पति बना चुका है। अगर आप भी धनवान बनना चाहते हैं तो इस चमत्कारी मंत्र को ध्यान से सुनिए, क्योंकि इस कलयुग में जागृत माने जाने वाले हनुमान जी की साधना भक्ति व्यर्थ नहीं जाती है। भक्तों, 11 मुखी हनुमान जी को अति बलशाली और चमत्कारी रूप में पूजा जाता है। यह स्वरूप उनके जबरदस्त पराक्रम, भक्ति और आध्यात्मिक शक्ति का प्रतीक है। 11 मुखों में हर एक मुख से हनुमान जी विशेष ऊर्जा और आशीर्वाद प्रदान करते हैं। 11 मुखी हनुमान जी में ब्रह्मांडीय शक्तियां समाहित हैं, जो भक्तों को अद्वितीय बल और साहस प्रदान करती है। इनके मंत्रों का जाप पाठ करने से शनि, राहु, केतु और अन्य ग्रहों के दोष दूर होते हैं और हनुमान जी की कृपा से व्यक्ति को अपार धन, ऐश्वर्य और समृद्धि प्राप्त होती है। अगर आप भी चाहते हैं कि आपको भी तुरंत अपार धन ऐश्वर्य की प्राप्ति हो, तो आप गलत कामों से दूरी बनाकर सही कर्म करते रहें। इस चमत्कारी मंत्र को सच्चे दिल से पूरा श्रवण करें, आपकी हर इच्छा पूरी होगी। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परं यंत्र मंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः। ॐ हनुमते नमः। श्रीं ह्रीं क्लीं नमः। धनं देहि देहि स्वाहा। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परं यंत्र मंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः। ॐ हनुमते नमः। श्रीं ह्रीं क्लीं नमः। धनं देहि देहि स्वाहा। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परं यंत्र मंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः। ॐ हनुमते नमः। श्रीं ह्रीं क्लीं नमः। धनं देहि देहि स्वाहा। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परं यंत्र मंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः। ॐ हनुमते नमः। श्रीं ह्रीं क्लीं नमः। धनं देहि देहि स्वाहा। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परं यंत्र मंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः। ॐ हनुमते नमः। श्रीं ह्रीं क्लीं नमः। धनं देहि देहि स्वाहा। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परं यंत्र मंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः। ॐ हनुमते नमः। श्रीं ह्रीं क्लीं नमः। धनं देहि देहि स्वाहा। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परं यंत्र मंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः। ॐ हनुमते नमः। श्रीं ह्रीं क्लीं नमः। धनं देहि देहि स्वाहा। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परं यंत्र मंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः। ॐ हनुमते नमः। श्रीं ह्रीं क्लीं नमः। धनं देहि देहि स्वाहा। कुम्भोद्भव दया सिन्धो श्रुतं हनुमतः परं यंत्र मंत्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितो मुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः। ॐ हनुमते नमः। श्रीं ह्रीं क्लीं नमः। धनं देहि देहि स्वाहा।
कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा
कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा
कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा
कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा
कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा
कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा
कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा
कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा
कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परम् यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परम् यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परम् यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुतस्सहे कवचं वायुपुत्रस्य एकादश मुखात्मनः ॐ हनुमते नमः श्रीं ह्रीं क्लीं नमः धनं देहि देहि स्वाहा। अगर आप भी इस मंत्र के प्रभाव से जीवन भर सुखी रहना चाहते हैं तो इस चमत्कारी मंत्र को 11 से 108 दिन तक जरूर सुनें। वीडियो को लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी बजाना न भूलें। धैर्य के साथ हनुमान जी पर भरोसा रखें। आपकी सभी मनोकामनाओं की पूर्ति शीघ्र होगी भक्तों।